देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वान्तसारिणे शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वान्तसारिणे शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वान्तसारिणे शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वान्तसारिणे शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो यो नः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वान्तसारिणे शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वान्तसारिणे शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। ॐ